अस्मद्गुरुभ्यो नमः। हरि ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य सर्ववद्यास्याः पारयस्याः वरदं विघ्नं विघ्नते सततं विश्वसेनं नमाश्रये। अस्य पूर्वोच्चरदेवमणसैकस्यां श्रीगतौ श्रीमान् तेजसगोत्रोद्भवस्य तोड्गुलूरु वेङ्कटेशनामधेयस्य धर्मवती रमादेवीनां समुद्रस्य ऋतीष्णामधेयस्य तेजसगोत्रस्य तोड्गुलूरु अशोककुमारनामधेयस्य अरुणानाम्नि तेजसगोत्रस्य तोड्गुलूरु रवीन्द्रनाथ अन्नपूर्णा पवन स्वाति प्रदीप हरितानाम्नि तेजसगोत्रस्य तोड्गुलूरु राजु पद्मारिधीनाम्नि मिथुनगढगोत्रस्य कस्तूरि प्रकाश प्रमोदरी चैतन्यरत्नामृताढ्यानाम्नि पडगधरगोत्रस्य उत्पलंची वसंतलक्ष्मी शिवचरण स्वप्न अव्यन्नामधेयस्य हिरण्यगोत्रस्य गंपा अशोक जानकी हरीश रचना यशवंत कीर्तन मयूरी नाम्नी कौंडिन्यगोत्रस्य मुरलीधर सुरेखा स्वाति श्रीदत्तु स्वप्ना नाम्नी बलदत्तगोत्रस्य सल्लाम श्रीराम रेणुका देवी हिरण्य हर्षितनामधेयस्य उत्सकलगोत्रस्य कांडसत्यरमेश अनुराधा रश्मिता नाम्नी पडगधरगोत्रस्य चोक्कारं रमेश चंद्र अनिता निशांत नीतीश नामधेयस्य सूर्यकलगोत्रस्य गुम्मडिल विजय कुमार शारदा राजशेखर शिल्पा साई तेजोमय साई तन्मय साई ईशान नामधेयस्य मधुपालगोत्रस्य नीलांबरराव अनुराधा नाम्नी बुधनगढगोत्रस्य माणिक्यराव अलवेलमंगा नाम्नी कश्यपगोत्रस्य तेयकुमंड सत्यनारायण राजु ज्योति मौलिका बिंदु साई श्रीनिवास नामधेयस्य मूलगलगोत्रस्य चंदा नागभूषण नामधेयस्य भारद्वाजगोत्रस्य रामकोटेश्वरराव श्रीदेवी अमोघा नाम्नी मूलगलगोत्रस्य तेरान प्रदीप कुमार वनजा नाम्नी शिवगोत्रस्य शंकर स्वप्न विशाल अमूल्या नाम्नी पेंडकगोत्रस्य बच्चो अमरनाथ करुणा नाम्नी ग्रंथिधरगोत्रस्य कौरराजज्ञ विश्वेश्वर मेघमाला नाम्नी बुधनगोत्रस्य एल्ले सिंगरज पद्मावती नाम्नी पायडगोत्रस्य पेंडा सत्यनारायण यादव नामधेयस्य नाभेडगोत्रस्य मिर्याल श्रीधर रमादेवी नाम्नी पुरजगरगोत्रस्य कंचल शेषावतार लक्ष्मी नरसिंह रेड्डी कृष्णानंद लक्ष्मी शेषसाय रमसिंह तारकराम श्रीकर नामधेयस्य मार्कंडेयगोत्रस्य मुनगाल शेषसाई वरप्रसाद शिरीषा ऋष्वंत रोहित नामधेयस्य रामेणगोत्रस्य एन रामरेड्डी नामधेयस्य रम्या वंशीधररेड्डी कृषिधररेड्डी नामधेयस्य चटवर्षगोत्रस्य मायादेवी नाम्नी సన్నిధి యాప్ ద్వారా ఇవాళ పద్మావతి అమ్మవారికి అభిషేకం జరిపించుకుంటున్న వాళ్ళ గోత్రనామాలు ఇప్పుడు చదవడం జరుగుతుందండి. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. శ్రీవత్సగోత్రస్య శతభిషా నక్షత్రజాతేన శ్రీమాన్ రేటూర్ వెంకటరమణ శర్మనామధేయస్య తద్రమపత్ని అనురాధా నక్షత్రజాతేన రేటూర్ కమలానామ్ని అస్య జ్యేష్ఠపుత్రస్య ఉత్తరాషాఢా నక్షత్రజాతేన रेटूर वेंकट सत्यसाई संतोष कुमार सर्वनामधेयस्य द्वितीयपुत्रस्य पूर्वफल्गुनी नक्षत्रजातेन रेटूर वेंकट लक्ष्मी नरसिंहसाई सर्वनामधेयस्य. ఇంతవరకు భక్తుల గోత్రనామాలు చదవడం జరిగింది. మీ గోత్రనామాలు అందులో వచ్చే ఉంటాయి, ఎందుకంటే రత్నాలయం భక్తులు బహుశా మీ గోత్రనామాలు వచ్చే ఉంటాయి. అది కాకుండా ఇవాళ ఎవరైతే సన్నిధి యాప్ ద్వారా అమ్మవారికి అభిషేకం జరిపించుకుంటారో వాళ్ళ గోత్రనామాలు కూడా చదవడం జరిగింది. ఇప్పుడు సంకల్పం చెప్తాం, మీరు అయిన తర్వాత మమ అనుకోండి. అత్యభక్తానాం ఆయురారోగ్య భోగవాద్య అష్టైశ్వర్య ప్రాప్త్యర్థం ధర్మార్థకామ మోక్షాఖ్య చతుర్విధ ప్రవృక్షార్థం ఆధ్యాత్మిక ఆదిదైవిక ఆదిభౌతిక తాపత్రయ నివారణార్థం కరోనా వ్యాధి నిర్మూలనార్థం అష్టలక్ష్మి అనుగ్రహ సిద్ధ్యర్థం రుణ విమోచనార్థం వ్యాపార అభివృద్ధ్యర్థం అఖండ విద్యా సముపార్జన సిద్ధ్యర్థం ఉన్నత విద్యా ఉద్యోగ ప్రాప్త్యర్థం కళ్యాణ ప్రాప్త్యర్థం సంతాన సిద్ధ్యర్థం సమస్త బాధ నివారణార్థం. ఇప్పుడు చెప్పినవన్నీ కూడా ఎవరెవరికి ఏమిటటువంటి అంటే వివాహం కాని వాడికి వివాహం అవ్వాలని, అదేవిధంగా చదువుకున్న వాడికి మంచి చదువు రావాలని, ఉద్యోగం కోసం ఎదురు చూసే వాడికి ఉద్యోగం రావాలని, వాళ్ళ తాలూకా కోరికలు నెరవేరాలని ఇప్పుడు చెప్పిన సంకల్పం అన్నమాట. అస్య శ్రీ పద్మావతి దేవతా పరబ్రహ్మణే నమో నమః ఇది మాసోత్సవేన పంచామృతాభిషేక మహోత్సవం చ కరిష్యే. మీరు ఇప్పుడు అందరూ మమ అనుకోండి, తత్ఫలితం మీకు లభిస్తుందన్నమాట. అమ్మవారి అనుగ్రహంతో చక్కగా అభిషేకాన్ని ప్రశాంతంగా ఓ పద్మావతి నమః అని అనుకుంటూ చూడండి. జై శ్రీరామ్.
पद्मावती देवी योर्महामनसाध्यायामि ध्यानम् ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षमस्तरनित्यवासरसिकां तत्क्षान्तिसम्पद्धिनीं पद्मालङ्कृतवाणिवल्लभैवां पद्मासनस्तां श्रियं वात्सल्यादिगुणोद्भरां भगवतीं वन्दे जगन्मातरं पद्मावती देवी नमः भोगश्रीनिवास स्पष्टा पद्मावती देवी नमः मनसाध्यायामि ध्यानं समर्पयामि। ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि यो नः प्रचोदयात् हस्तयो अर्घ्यं समर्पयामि। श्रीनिवनामचक्रमेश्वरोपरामयः ततो धर्मादायः पादयोपाद्यं समर्पयामि। ओम मापः पुनन्तु पृथिवीं पूषावनागमां पुनन्तु ब्रह्मभूतावनागमां मुखे आचमनं समर्पयामि। దంతదామనం కృత్వా అమ్మవారికి పడుతూ ఉంటున్నాం చూడండి. తద్విష్ణు పరమం పరమందనా వక్ష్యంతి సూరయః దివే వదక్షురాగతం దంతదామనం కృత్వా జిహ్వన్నిర్లేఖనం నాలుగు గీస్తున్నాం. ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి तन्नो विष्णुः प्रचोदयात् जिह्वन्निर्लेखनं कृत्वा गण्डूषण आचमनं कृत्वा मुखप्रक्षालनं कृत्वा तैलाभ्यञ्जनं तैलम् ॐ वामदेव्येन साम्नाम षट्कारेण वज्रेण वरजातीन्द्रेण स्वयतो वयं भूस्ता पद्यावदण्डिरः कृञ्जो वृतान्यः प्रति तैलाभ्यञ्जनं कृत्वा अम्मवारिकि मूलराज्यम् उद्बत्तनं कृत्वा वारिणा संक्षाळ्य ॐ भूयिष्ठामयो भुवस्तानौ चेतसाधना महेराय दक्षते यो वश्यवदमोदसत्त्वस्य मानिकेनः उततीर्वमातरः तस्मान्समामो यस्य क्षयाय जीवः आपूजनयदाचरः त्रिश्रुतर्विषिञ्चाः कनककङ्कतेन केतान् संशोध्य ॐ मतो देवा अवन्तु नो यतो विष्णुर्विचक्रमी पृथिव्यां तत्सदामही कनककङ्कतेन केतान् संशोध्य गंधवर्ण संक्षाळ्या ओम गंधद्वारां दर्शां नित्यपुष्टां करीक्षणे ईश्वरीं सर्वभूतानां सामिलोपभगे श्रियं गंधवर्ण संक्षाळ्या ओम गंधद्वारां दर्शां नित्यपुष्टां करीक्षणे ईश्वरीं सर्वभूतानां सामिलोपभगे श्रियं गन्धवर्ण संक्षाळ्या त्रिश्रुतरविषिञ्चा ॐ बोधिष्ठामयो भुवस्तानौ चेतसाधना महेराय दक्षते यो वश्यवदमोरसस्तस्य मातयदेहः उततीरिव मातरः అమ్మవారికి పాలతో అభిషేకం జరుగుతుంది. ఓం ఆప్యాయస్వ సదమేతుదే విశ్వతస్వమనుష్ణ్యం భవాజ్జసనంగదే హరి ఓం हिरण्यवर्णां हरणीं सुवर्णवदनस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं दातवेदो ममाः तां महावहजातवेदो लक्ष्मीं वनवगामिनीं यस्यां हिरण्यं विन्देयं यामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां
भक्तिनाथप्रबोधिनी श्रियं देवी वक्महे श्रीमादेवी प्रदाम् तां स्मितां हिरण्यप्राकारामाद्रां वदन्तीं तृप्तां तर्पयन्ति पत्नीं स्थिरां पद्मवर्णां तां योगस्वये श्रियम् चन्द्रां प्रभातां यमुनां वदन्तीं श्रियं लोके देवदुष्टां तां वन्दे शरणमहं प्रपद्ये श्रीर्वेदस्य दातां मुने आदित्यवर्णीतपतो निजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य पराजयवदानुदन्तु मायान्तरायाद्यवाक्यारती उपैतु मां देवत्रगः कीर्तिश्रवणयातः प्रादुर्भूतोऽस्मिन् चेत्विबुद्धिं ददातु मे स्तुत्यपातानादेशामलक्ष्मीर्नाशयाम्यहम् अभोधिमकबुद्धिश्च सर्वानिर्णयेत्रहातु गन्धद्वारां दुरादर्शां नित्यवष्टां करीषणीम् ईश्वरीं सर्वभूतानां सामिहोमभगे श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे रजतु मनसच्चित्तमाभूयिपादस्य महीमहि पशूनां रूपमनद्वयश्रीश्रेतां कदमेन प्रजाभूतामयसम्भवरक्रमात् श्रियं पातय मे पुरे मातरपद्मानि आमरसुगन्धवृक्षाणि श्रीनवतमेवरे निजदेवीं मातरं श्रियं पातय मे पुरे आर्द्रां पुष्करिणीं सुवर्णां क्षेममालिनीं सूर्यां हिरण्मयीं नदीं नमः आर्द्रां चकरणीं यष्टिं लिङ्गणां पद्ममालीं चन्द्रां हिरण्मयीं नदीं जातवेदो नमः शामहाराजवेदो नदीं प्रणवनामिनीं यस्यां हिरण्यं प्रभूतं गावोदात्योऽस्मा विद्येयं पुरुषानहम् यत्सुचिः प्रियतो भूत्वानुज्ञाराज्यमन्वहम् श्रियः पञ्चदशनन्दश्रीकामस्तरमन्दवेत् आनन्दकर्तमस्यैव चिक्रीतैः विश्रुताः हृदयस्वैत्र्यः पुत्राः स्वयं श्रीदेवी देवता पद्माधरे पद्मपूरो पद्माक्षी पद्मसम्भवे अम्बाम्बरस्य पद्माक्षी येन सौख्यं लभाम्यहम् अस्वदायै च गोदायै धनदायै च महाधने धनये सुधनायै सर्वकामार्थसते पुत्रपौत्रधनं धान्यं अक्षस्वादविमोदनं प्रजानां भवति आयुष्मन्तं करोतु मां चन्द्राभां सूर्याभां विजमेश्वरीं चन्द्रसूर्याग्निसर्वाः श्रीमहालक्ष्मीमुपामहे धनमग्रधनवायुधनसूर्योधनम्बतो धनमिन्द्रो बृहस्पतिर्वरुणमस्तुते वैनतेयसोममगिरिहोमगिरिरुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी नक्रोदोषमान्तर्यं नरोगो नातु भामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तवेत्तदा सरिषन्तु देविनां वदतिभो अभ्रश्यरिज्जिरः रोहन्तु सर्वबीजान्य ब्रह्मस्त्रिषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मसहायसाक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्वा यादावस्मादनस्तामुदरजयी पद्मभद्राजसाक्षी गम्भीराभक्षणादिसमसर्वगिता प्रवस्तोत्तरीया लकीर्जुर्गेन्द्रे मणिनगरी शान्ता हेमरूपै विद्यन्तारसमहस्तामोपरूपेण लक्ष्मीं क्षीरसमुद्रदानतनयां श्रीरङ्गरामेश्वरीं राजीभूतसमस्तदेवपरितां लोकैकदीपान्तुरा श्रीमन्मन्दकराक्षरब्धविभवद्ब्रह्मेन्द्रलङ्काधरां स्वां त्रैलोक्यकुटुम्बिनीं सर्विदां वन्दे पुत्रप्रियां
सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीर्वरलक्ष्मीर्वरदां परां सुशोभासमभीतिमुद्रां करेर्वहन्तिं बालाकोटिप्रतिमां त्रिनेत्रां परेहमुपां जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते महादेवी विद्महे विष्णुपतिर्धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम शांति शांति शांति। ओम घृतं विविक्षरे घृतमस्य योनि घृते स्थितो घृतमवस्य धाम अनुस्मरमावहमानय स्वाहा घृतं विषवक्षिहव्यम्। ओम शुक्रमति ज्योतिरसि तेजोसि देवो वसुपिता पुनः स्वच्चित्रेण पवित्रेण वसु सूर्यस्य रश्मिः इति कृतेन नवनं कृत्वा कृतस्नानं समर्पयामि। ॐ पद्मावतीदेवी नमः। आप्यायस्वस्तमेतु देवीश्वरस्वमर्षयं भवास्य सङ्गते। ॐ तदिग्रामुष्णो अकारिकं विष्णो रस्वस्य वासिनः सुरभिनो काकरतु प्राणायोऽमृतायतु। कृतं विवीक्ष्यते कृतमस्य योनि कृते स्थितो कृतमवस्य धाम अनुष्पदमावहमानयस्व स्वाहा कृतं वृषभवक्षहव्यम्। मधुवादारुताय देव दुःखिनन्ति सिन्धवः मासीन्दस्तं पूषमी मधुनस्तमुदोकरीमधवत्पाद्यवदप्रदा मधुद्यौरस्वनः पितामनुमान्नो मनःप्रजन्मनुमागुहन्तु सूर्यः मान्वीकालो भवन्तुनः। मधुस्नानं समर्पयामि कृतस्नानं समर्पयामि क्षीरेण दधिस्नानं समर्पयामि शर्करोदकम्। ओम का शर्करा अभवन्ता शर्करानागं शर्करत्वं वज्रो वै शर्कराः पशुरस्य शर्कराभि अग्निं परिणोति वज्रो वैवाहं पशुं परिगृह्णाति तस्मात् वज्रेण पदमपरिगृहीता तस्मात् तेगानस्ते शोरोपहरते त्रिसप्ताभिः पशुकामस्य शर्करोदकस्नानं समर्पयामि। ओम सा शर्करा अभवन्तः शर्कराणागं शर्करत्वं वज्रो वै शर्कराः पशुरग्निर्यः शर्कराभिः अग्निं परिणोति वज्रो नैवास्मै पशुं परिगृह्णाति तस्मात् वज्रेण पदमपरिगृहीता तस्मात् तेजानस्ते शोरोपहरति त्रिसप्ताभिः पशुकामस्य हरिद्राभिषेकं कृत्वा ॐ हिरण्यवर्णाः स्तयपावकाः यामुदाकश्चरो यादुरः अग्निया गर्भं जडेरुवाप्तानः पश्यद्भक्त्यो नाभवन्तु यादागं राजा वर्णो यादिमध्ये मत्यां कृते अवपश्यञ्जनानां मधुसुदस्सुदयो या पावकाः तानः पश्यद्भुक्त्यो नाभवन्तु। यासाः देवादिभिः कृण्वन्ति भक्षं यान्तरिक्षे बहुधा भवन्ति याः पृथिवीं वयतो नृते शुक्रास्तानः पश्यद्भुक्त्यो नाभवन्तु। शिवेन मा चक्षुषा वत्सना शिवया ततो असदसर्वं मे सर्वागुं लक्ष्मीगुं रक्षजो वेदो इति हरिद्राभिषेको अस्तु। ओम प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मना। वाचं पद्मालयां पद्मां सुरीं स्वाहां सदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां धावरीं अदितिं ददितिं दीप्तां वसुधां वसुधारिणीं
नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहवरां बुद्धिमनगां हरिवल्लभां अशोकाम् अमृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमाधरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियार्हां पद्ममालां देवीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादां मुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां तुलसीताम् आह्लादजननीं पुष्टिं शिवां शिवजननीं विमलां विश्वजननीं तुलसीं दारिद्र्यनाशिनीं लीलपुष्करणीं शान्तां शुक्लमाल्यां परां श्रियं भास्करीं विकल्पजयां भरां यशस्वरीं वसुन्धरां वाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं प्रेणसौम्यां शुभप्रदां रूपवेश्वरगदानन्दां वरलक्ष्मीं सुप्रसदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकाळीं सर्वभीष्टसमात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं मातरं नमामि कमले कमलाङ्गसाक्षी श्रीविष्णुकमलवासिनी सुखमातः क्षीरोदये कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समसां शरण्ये ॐ या भरणीर्यावला पुष्पाणा पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वकं महतः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं यस्मादस्मात् संप्रीत्य अतः शान्तिं प्रयच्छति ॐ त्वं मेऽहं मे गुणस्तं सर्वजगतं वेदपूर्वमाणाय एतज्जानाति सिद्धान्तमपदमाकरीताक्रोशेन वाक्शोधकस्य ईशनाशुमोरुणसुरोधमादिविद्यात् अनन्ततत्त्वकथानीतैते कृकलये तुभ्यवक्षस्तमर्थं देवदेवसुरासिद्धातीर्थागतमर्ष्य तत्सेवार्थं सिद्धां सर्वैस्नामैकान्तदाथया सर्वमङ्गलसंस्कृत्या वेदवाद्यादिघोषणैः सहस्रधारयासां कर्तुं देवं प्रसीदमो गोविन्द नारायणाय विद्महे वासुदेवाय धीमहि देव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात् श्रीभगवतीदेव्यो नमः पञ्चामृताभिषेको अस्तु ॐ अग्निर्मूर्धादिभक्तपुष्पतिः पृथिव्यायमपां नील रेतागं जिन्वती ॐ अग्निर्मूर्धादिभक्तपुष्पतिः पृथिव्यायमपां रेतागं जिन्वती आसान्तानां सौमनसंप्रदां सौभाग्यं तनु अग्नेरणं प्रदां भूत्वा सन्नश्ये सुकृतायकम् ॐ मूर्धानं दिवो अरतिं पृथिव्या वैश्वनरमृताय दातमग्निं कवितुं सम्राजावलिं जनानामासन्नमाद्रं जनगन्तदेवाः चतुर्वेद धूपेन आर्थान् केशान् संविशोष्य लोकमें समवार के चतुर्वेद धूपेन आर्थान् केशान् संविशोष्य ओम शांति ओम शांति ओम शांति धूपमाग्रापयामि दीपं संदर्पयामि धूपदीपानन्तरं आचमनं समर्पयामि
निवेदनं च करोमि फलं निवेदयामि ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं प्रक्षालयामि पार प्रक्षालयामि मुखं प्रक्षालयामि गणभूषण आचमनं समर्पयामि ताम्बूलं पूगीफलैश्च कर्पूरैः नागवल्लीजलेयं मूर्धासोदनमायुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलं समर्पयामि मङ्गलैराकरम् मानोहिरं नित्याववेदोगावः सम्पूर्णं जगत् अविष्टरत्नाय हीरामापरिमादया सम्प्राजं च व्यासयितां श्रीविद्याधरोपुरे लक्ष्मीनाः सुत्यां केशयामो मा जगत्यामि एकस्मात् प्रियाणां गोविन्दा आनन्दमकरनीराजं संदर्शयामि मोक्षिंचुकोंडि हारतिकी गोविंदा मंत्रहीनं क्रियाहीनं भक्तिहीनं जनार्दना यत्कृतं त्वया देव परिपूर्णं ददतुते उपचारापरेतेन सुताहरात्मया अपचारान् मां सर्वान् क्षमस्व पुरुषोत्तमां स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महिमैषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रिये वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सर्वं तस्मै नारायणाय समर्पयामि श्रीमन्नारायणाय समर्पयामि लक्ष्मीनारायणाय समर्पयामि सर्वं श्रीपद्मावतीदेव्यो नमामि शरणागतास्तु लोकाः समस्ताः सुखिनो भवन्तु अस्तय ब्राह्मणाय चतुस्सागरपर्यन्तं गोब्राह्मणैः शुभभूतार्घ्ये सवारः सत्यवारद्वारः श्रेयान् श्रीप्रदान् भारद्वार पुत्राः फलसूत्रक्षिशाकान्तानि फणिमात्रान् धर्मधर्मान् अहंभो अभिमानये జై శ్రీమన్నారాయణ. ఇక్కడతో ఆన్లైన్లో అంటే సన్నిధి యాప్ ద్వారా చూస్తున్నటువంటి లేకపోతే బుక్ చేసుకున్నటువంటి మీ అందరికీ కూడా పద్మావతి గారి యొక్క అమ్మవారి అభిషేకం చక్కగా ఇంతవరకు చూసి ధరించారు. ఇక్కడతో అభిషేకం అయిపోయింది. ఈ యొక్క అభిషేకం వల్ల ఈ యొక్క వర్షాలు తగ్గి ప్రజలందరూ హాయిగా ఉండి ఎవరూ చనిపోకుండా ఆరోగ్యంగా ఉండి కరోనా వ్యాధి బారిన పడకుండా మీ అందరూ సుఖ సంతోషాలతో ఉండి ఈ జగత్తంతా అభివృద్ధి జరగాలని మనఃపూర్వకంగా కోరుకుంటూ ఇక్కడతో ఈ యొక్క అభిషేకం పూర్తయిందండి. జై శ్రీమన్నారాయణ. శ్రీమతి రామానుజాయ. ఇక్కడతో ఈ లైవ్ దర్శనం మీకు పూర్తవుతుంది. జై శ్రీమన్నారాయణ.